श्रीमन्नारायणीयं दशकं 76 गत्वा सान्दीपनिमथ चतुष्षष्टिमात्रैरहोभिः सर्वज्ञस्त्वं सह मुसलिना सर्वविद्या गृहीत्वा पुत्रं नष्टं यमनिलयनादाहृतं दक्षिणार्थम् दत्त्वा तस्मै निजपुरमगानादयन् पाञ्चजन्यम् स्मृत्वा पशुपसुदृशः प्रेम भारप्रणुन्नाः कारुण्येन त्वमपि विवशः प्राहिणो रुद्धवन्तम् किं चामुष्मै परमसुहृदे भक्तवर्याय तासाम् भक्त्युद्रेकम् सकलभुवने दुर्लभम् दर्शयिष्यन् त्वन्माहात्म्यप्रतिमपिशुनम् गोकुलम् प्राप्य सायम् त्वद्वार्ताभिर्बहुसरमया मातनन्दम् यशोदाम् प्रातर्दृष्ट्वा मणिमयरथम् शङ्किताः पङ्कजाक्ष्यः श्रुत्वा प्राप्तम् भवदनुचरम् त्यक्तकार्याः समीयुः दृष्ट्वा चैनम् त्वदुपमलसद्वेषभूषाभिरामम् स्मृत्वा तव विलसितान्युच्चकैस्तानि तानि रुद्धालापाः कथमपि पुनर्गद्गदाम् वाचमोचुः सौजन्यादीन् निजपरभिधामप्यलम् विस्मरन्त्यः श्रीमन् किं त्वम् पितृजनकृते प्रेषितो निर्दयेन वासौ कान्तो नगरसुदृशाम् हाहरे नाथपायाः आश्लेषाणाममृतवपुषो अन्तते चुम्बनानाम् उन्मादानाम् कुहकवचसाम् विस्मरेत् कान्तकाव रासक्रीडा लुलितललितम् विश्लथः केशपाशम् मन्दोद्भिन्नश्रमजलकणम् लोभनीयम् त्वदङ्गम् कारुण्याब्धे सकृदपि समालिङ्गितुम् दर्शयेति प्रेमोन्मादाद्भुवनमदन त्वत्प्रियास्त्वाम् विलेपुः एवम् प्रायैर्विवशवचनैराकुला गोपिकास्ताः त्वत्सन्देशैः प्रकृतिमनयत् सोऽथ विज्ञानगर्भैः भूयस्ताभिर्मुदितमतिभिस्त्वन्मयीभिर्वधूभिः तत्तद्वार्ता सरसमनयत् कानिचिद्वासराणि त्वत्प्रोद्गानैः सहितमनिशम् सर्वतो गेयकृत्यम् त्वद्वार्तैव प्रसरतिमिथस्तैव चोत्स्वापलापाः चेष्टाः प्रायस्त्वदनुकृतयस्त्वन्मयम् सर्वमेवम् दृष्ट्वा तत्र व्यमुहदधिकम् विस्मयादुद्धवोऽयम् राधायामे प्रियतममिदम् मत्प्रियैवम् ब्रवीति त्वम् किम् मौनम् कलयसि सखे मानिनि मत्प्रियेव इत्याद्येव प्रवदति सखी त्वत्प्रियो निर्जने माम् इत्थम् वादैररमयदयम् त्वत्प्रियाम् उत्पलाक्षीम् येष्यामिद्रागनुपगमनम् केवलम् कार्यभारात् विश्लेषेऽपि स्मरणदृढता सम्भवान् मास्तु खेदः ब्रह्मानन्दे मिलति न चिरात् सङ्गमो वा वियोगः तुल्यो वस्त्यादिति तव गिरा सोकरो निर्व्यथास्ताः एवम् भक्तिः सकलभुवने नेक्षिता न श्रुता वा किं शास्त्रौघैः किमिह तपसा गोपिकाभ्यो नमोऽस्तु इत्यानन्दाकुलमुपगतम् गोकुलादुद्धवन्तम् दृष्ट्वा हृष्टो गुरुपुरपते पाहि मामामयोघात् श्रीहरये नमः।